जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। चतुर्दशोऽध्यायः गुणत्रयविभागयोगः, त्रयोविंशतितमः श्लोकः। उदासीनवत् आसीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् गुणत्रयविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, ये गुणत्रयाणां पारं गच्छन्ति ते उदासीनवत् आसीनाः गुणैः प्रभावैः वा न विचाल्यन्ते। त्रिगुणानां कर्म इति जानन् सः आत्मा अवतिष्ठति नेङ्गते च। सततम् आत्मनि ध्यायन्तः ते आत्मनः परं किमपि न स्मरन्ति। कामक्रोधादित्रिगुणप्रभावैः ये ते बाधिताः न भवन्ति अर्जुन। एवं श्रीकृष्णपरमात्मा कथम् आत्मा गुणत्रयप्रभावैः बाधितः न भवति इति अत्र स्पष्टीकरोति। अतः आत्मनि सततं ध्यायन्तः अस्मासु कामक्रोधादिभावनाः ये भवन्ति ते गुणत्रयैः प्रभावाः एव भवन्ति इति अवगच्छन्तः वयं सर्वे कामक्रोधैः बाधिताः न भवामः इति प्रयत्नं कुर्मः। अपि च सत्त्वगुणं वर्धयितुं रजोगुणं तथा तमोगुणं न्यूनीकर्तुं गुणत्रयैः बद्धाः न भवितुं च वयं सर्वे स्वस्वकर्माणि श्रीकृष्णपरमात्मने कृतसेवा इति मत्वा तथा वयं सर्वे श्रीमन्नारायणस्य हस्ते स्थितसाधनानि स्मः इति अवगच्छन्तः स्वनियमितकर्माणि कुर्मः। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः श्रीमन्नारायणप्राप्तिः एव जीवलक्ष्यम् इति मत्वा तदर्थं शरीरस्य सदुपयोगं कुर्वन्तः श्रीमन्नारायणे शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्य पूजा, तपः, यज्ञः
किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। उदासीनवत् आसीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते। ॐ उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते।